श्रीस्तुति। श्रीमान् वेङ्कटनाथार्य कवितार्किङ्गकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ईशानां जगतस्य वेङ्कटपते विष्णु परां प्रेयसीं तद्वक्षस्थलनीते वासरशिखां तच्छान्ति संवर्धिनां पद्मालङ्कितपाणिपल्लवयुगां पद्मसनस्थां श्रियां वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं। मानातीतप्रतितव्योमां मङ्गलं मङ्गलानां वक्षस्पीठे मधुविजयिनो भूषयन्ति सकान्त्या प्रत्यसाणुसविकमहिमा प्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यं प्रपद्ये। आविर्भावकलशजलदाबद्धरेवापि यस्य स्थानं यस्य सरसिजवनं विष्णुवक्षस्थलं वा भूमौ यस्य भुवनमखिलं देवि दिव्यां पदं वा स्तोकप्रगिरणवदिगुणास्तूयसे सा कथं तं स्तोतव्यतं दिशति भवती देहिभिः स्तूयमाना तामेव त्वामनितरगतिस्तोस्तुमासं समानः। सिद्धारम्भा सकलभुवनश्लाघनीयो भवेयं सेवापेक्ष तव चरणयो श्रेयसे कस्य न स्यात्। यत्सङ्कल्पात् भवति कमले यत्र देहिनमीषां जन्मस्तेम प्रलयरचना जङ्गमा जङ्गमानां तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलक्ष्यारसङ्घं निष्प्रत्युव प्रणयघटितं देवि नित्यानपायं विष्णुत्तं चेतनवदिगुणां द्वन्द्वमन्योन्यलक्ष्यं शेषचित्तं विमलमनसां मौलयस्य श्रुतीनां सम्पदन्ते विहरणविधौ यस्य संज्ञा विशेषा उद्देशत्वं जननि भजतो रुजितोपाधिगन्धं प्रत्येकरूपे हविषिवयोरेकशेषित्ययोगात् पद्मे पत्युस्तव च निगमै नित्यमान्विषमाणे नावच्छेदं भजति महिमा नर्तयन्मानसं न पश्यन्ति सुश्रुतिषु परितः सूरिवृन्देन सार्धं मध्ये कृतं त्रिगुणफलकं निर्मितस्थानभेदं विश्वादिशं प्रणयिनी सदा विभ्रमदूतवीतौ ब्रह्मोसादा ददति उभयोरक्षसारप्रचारम् अशेषाना तमसि जगतः संश्रयन्ति मुकुन्द लक्ष्मीपद्मा जलधितनया विष्णुपत्नेन्दिरेति अन्यमानि श्रुतिपरिपणान्येवमावर्तयन्त नावर्तन्ते दुरितपवने प्रेरिते जन्मचक्रे त्वामे बाहु कतिचिदपरे त्वत्प्रियं लोकनाथं किन्तैरन्तकलहमलिनै किञ्चिदुत्तीर्यमग्नै त्वत्सम्प्रीत्यै विहरति हरौ सन्मुखिनां श्रुतीनां भावारूढो भगवति युवां दैवतं दम्पतीनाम् आपन्नार्ति प्रशमनविधौ बद्धदीक्षस्य विष्णु आचखिस्त्वं प्रियसचरीं मैकुमतो प्रपन्नां प्रादुर्भावरपि समतनु प्राप्तमुन्नीयसे त्वं दूरोक्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गै दत्ते शोभां हरिमकरते तावकी मूर्तिराध्या तन्वी तुङ्गस्तनवरलता तप्तं जामूनदाभा एसं गच्छन्तुदयनिलये नित्यमानन्दसिन्ध इच्छा वेगोल्लसितलहरी विभ्रमं व्याप्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्भुभूति यद्भुभाङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा एसं नित्यं नयनशतके रेकलक्ष्यं महेन्द्र पद्मे तासां परिणतिरसो भावलेस्तदीयै अग्रे भर्तु सरसिजमये भद्रपीठे निशाम्णाम् अम्बोराशेरधिगतसुधा सप्लवादुतितां त्वां पुष्पसारस्थगितभुवनै पुष्कलावर्तकाध्यै क्लिप्तारम्भा कनककलशैरव्यसिञ्चान् गजेन्द्र आलोक्या त्वाममितसहजे विष्णुवक्षस्थलस्तां शापाक्रान्ता शरणमगमन् सावरोधा सुरेन्द्र लब्धा भूयस्त्रिभुवनमिदं लसितं तत्कटाक्षै सर्वकारस्थिरसमुदयां सर्वदां सम्पदां निर्विशन्ति। आर्तत्राणव्रतिभिरमिता सारनीलाम्बुवाहै अम्भोजानामुषसि मिषताम् अन्तरङ्गे अपाङ्गै। यस्यां यस्यां दिशि विहरते देवी दृष्टिः तदीया तस्यां तस्यां महमहमिकां तन्वते सम्बदोगा। योगारम्भतरितमनसो युष्मदैकान्तयुक्तां धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूर्मे धनपतिगृहादम्बरादम्बुदेर्वा धारा निर्यन्त्यधिकमधिकं वाञ्छितानां वसूनां। श्रेयस्कामा कमलनिलये चित्रमानाय वाचां चूडापीडं तव पदयुगां चेदसा धारयन्तः छत्रच्छाया सुभगशिरसा सामरस्मेरपार्शः श्लाघा शब्दश्रवणमुदिता सगविणं सञ्चरन्ति। ऊरीकर्तुं कुशलमखिलं देवीं जेतुमादीनरातिं दूरीकर्तुं दुरितमखिलं त्यक्तुमाद्यामविद्यम्। अम्बस्तम्भवधिकजननग्रामसीमान्तरेखम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननिवयोरेकसेवाधिकारे मायालीडं विभवमखिलं मान्यमानास्त्रीणाय प्रीते विष्णोस्तव च कीर्तिना प्रीतिमन्तो भजन्ते। बेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुं सेवे देवी त्रिदशमहिला मौलिमालार्चितं ते सिद्धिक्षेत्रं समितविपदां सम्पदां पादपद्मं यस्मिन् निःशमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्यः। सानुप्रासप्रकटितयै सान्द्रवासाल्यनिग्धै अम्बस्निधैरमितलहरी लब्धस ब्रह्मचार्यैः धर्मे तापत्रये विरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनगैराद्रयेत्था कटाक्षैः सम्पदन्ते भवभयतमिव नवस्तात्प्रसादात् भावः सर्वे भगवति हरो भक्तिमुदेलयान्तः। याचे किं त्वामहमिह यतः शीतलोधारशीलां भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धां माता देवी तमसि कमले वासुदेवो पिता मे जाता सोऽहं जननी वयोरेकलक्ष्यं दयायः दत्तो युष्मत्परिजनदया देशिकैरप्यतस्तं किं ते भूय प्रियमिति किल स्मेरभक्तां विवासिः। कल्याणनाम विकलनिधि कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमान्दारमाला सम्पदिव्या मधुविजयिनीं सन्निधत्तां सदा मे सैषा देवी सकलभुवना प्रार्थना कामधेनु। उपचितगुरुभक्तेरुथितं वेङ्कटेशात् कलिकलुषिनिभीर्ते कल्पमानं प्रजानं सरसिजननिलयाय स्तोत्रमेत पठन्तः सकलकुशलसीमां सर्वमं भवन्ति। उपचितगुरुभक्तेरुथितं वेङ्कटेशात् कलिकलुषनिभीर्ते कल्पमानं प्रजानं सरसिजननिलयाय स्तोत्रमेत पठन्तः सकलकुशलसीमां सर्वभौमां भवन्ति। कविता किङ्गसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। कवितार्किङ्गसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते रामानुजाय।